मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। प्रश्नोत्तरार्थं चर्चार्थं गणः अपि निर्मितः, गूगल ग्रुप् निर्मितमस्ति। अतः सर्वेषां प्रश्नानां पाठकाले एव उत्तरं न स्यात्। एवञ्च तत्रापि प्रश्नाः भवितुमर्हन्ति। ये उत्तरं जानन्ति, सर्वेषाम् उत्तरं मया एव दातव्यम् इत्यपि नास्ति। ये प्रश्नानाम् उत्तरं जानन्ति ते तत्र उत्तरं दातुं शक्नुवन्ति। एवञ्च सर्वेषाम् अध्ययनं तेन कारणेन प्रचलति। एतावता अस्माभिः माहेश्वरसूत्राणि दृष्टानि। तत्र केषां वर्णानाम् इत्संज्ञा वर्तते इति अपि दृष्टं। केन सूत्रेण इत्संज्ञा इति निरूपितम्। अन्योन्याश्रयदोषः परिहृतः। प्रत्याहारः कथं कर्तव्यः इत्युक्तम्। लण् इत्यस्मिन् सूत्रे यः अकारः तस्य इत्संज्ञा वर्तते, तच्च उपदेशे अजनुनासिक इति सूत्रेण इत्यपि पठितं। कानिचन वाक्यानि कौमुद्यां न पठितानि गतपाठे, अतः तानि वाक्यानि इदानीं पठ्यन्ते। अर्थः उक्तः अस्ति, वाक्यानि न पठितानि आसन्। उपदेशे अजनुनासिक इतः पठामि। उपदेशे अनुनासिकः अच इत्संज्ञः स्यात्। एतस्य अर्थः उक्तः अस्ति। अनुनासिकः यः अच सः इत्संज्ञां प्राप्नोति। अतः लण् इत्यत्र यः अकारः सः अनुनासिकः, तस्मात् तस्य अकारस्य इत्संज्ञा वर्तते। तदा प्रश्नः भवति, कः अनुनासिकः कः निरनुनासिकः इति ज्ञानं कथम्? दृष्ट्वा तु न ज्ञायते। लेखने तु अनुनासिकः इति लेखनं नास्ति। अतः उक्तं शिष्यपरम्परा एव प्रमाणम्। तदेव प्रतिज्ञानुनासिक्याः पाणिनीयाः। पाणिनीयाः इत्यस्य पाणिनिशिष्याः इत्यर्थः। एवञ्च शिष्यपरम्परया एव कः वर्णः अनुनासिकः कः न इति अवगन्तव्यम्। शिष्यपरम्परया इत्यनेन कः अर्थः? तत्र अध्यापनेन ज्ञायते, अथवा व्याख्यानं यदि अवलोकयन्ति तत्र उल्लिखितं भवति, अयम् अनुनासिकः अतः इत्संज्ञा अस्ति इति उल्लिखितं भवति। तद्वारा अस्माभिः कः अनुनासिकः कः न इति निर्णयः प्राप्तव्यः इति प्रतिज्ञानुनासिक्याः पाणिनीयाः इति पङ्क्तेः अर्थः। ततः लण् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा इत्यस्ति। तत्र माहेश्वर सूत्रेषु कथमस्ति? हयवरट् लण् इति सूत्रद्वयम्। हयवरट् इति प्रथमं, ततः लण् इति द्वितीयं सूत्रम्। अस्तु, अत्र लण् इत्यस्मिन् सूत्रे यः अकारः वर्तते सः इत् इति निरूपितम्। इत्संज्ञायाः किं प्रयोजनम् इति प्रश्नः भवति। तस्य उत्तरम् अनेन वाक्येन दीयते। माहेश्वरसूत्रेषु इत्संज्ञायाः किं प्रयोजनं? प्रत्याहारनिर्माणं प्रयोजनं। बहवः प्रत्याहाराः
अस्माभिः दृष्टाः अण् अच् हल् इत्यादयः। लण् सूत्रे यः अकारः तस्यापि इत्संज्ञा वर्तते। किमर्थं? प्रत्याहार निर्माणार्थं। कः प्रत्याहारः क्रियते अनेन अकारेण इति चेत् र इति कश्चन प्रत्याहारः। कथं र इति प्रत्याहारः? हयवरट् इत्यत्र रेफः अस्ति। लण् इत्यत्र अकारः। ऋ प्लस् अ, र इति कश्चन प्रत्याहारः। यथा अण् इति प्रत्याहारः कृतः, इत्संज्ञकः वर्णः नकारः, इत्संज्ञकवर्णम् आश्रित्य अण् इति प्रत्याहारः यथा कृतः, तद्वत् इत्संज्ञक अकारमाश्रित्य र इति कश्चन प्रत्याहारः क्रियते। किमर्थं र प्रत्याहारः इति प्रश्नस्य उत्तरम् अग्रे अस्ति। तस्य प्रयोजनं पाणिनेः सूत्रेषु वर्तते। किन्तु इदानीं किं ज्ञातव्यं? र इति कश्चन प्रत्याहारः अस्ति। तस्मिन् प्रत्याहारे के वर्णाः सन्ति इति चेत् मध्ये विद्यमानः वर्णः आदिमः वर्णः। मध्ये कः वर्णः अस्ति? लकारः वर्तते मध्ये। ल इत्संज्ञकवर्णं विहाय टकारः अस्ति, तस्य इत्संज्ञा अस्ति, अतः तं त्यक्त्वा अन्यः कः वर्णः वर्तते? ल इति कश्चन वर्णः अस्ति। प्रथमः वर्णः रेफः। अतः र प्रत्याहारे वर्णद्वयम् अस्ति, ऋ पुनः लृ। द्वयोः वर्णयोः संज्ञा र इति, ऋ लृ अनयोः वर्णयोः संज्ञा। तदेव अत्र उक्तं। पुनः पंक्तिं पठामि। लण् सूत्रस्थ अवर्णेन, लण् इति सूत्रे विद्यमानः अकारः, तेन लण् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः। उच्चार्यमाणः रेफः, रेफः कुत्र अस्ति? हयवरट् इत्यत्र वर्तते। उच्चार्यमाणः रेफः अर्थात् कथम् उच्चार्यते? र इति उच्चार्यते। अवर्णेन सह रेफः र इति उच्चार्यते। उच्चार्यमाणः रेफः र ल, रलयोः संज्ञा। र इति र ल अनयोः द्वयोः वर्णयोः संज्ञा इति। अकारस्य इत्संज्ञा इति यदुक्तं पूर्वं, तस्य प्रयोजनम् अत्र दर्शितं। नाम र इति प्रत्याहारकरणमेव प्रयोजनं। र प्रत्याहारस्य किं प्रयोजनम् इति प्रश्नस्य उत्तरम् अग्रे सन्धिप्रकरणे लभ्यते। अतः तद्विषये इदानीं चिन्ता मास्तु। अग्रिमः विषयः र इत्येव प्रत्याहारः। अस्तु, तत्तु पुनः इत्संज्ञकवर्णेन सह प्रत्याहारः कर्तव्यः। अत्र अकारस्य इत्संज्ञा अस्ति, अतः र इति प्रत्याहारः क्रियते। अन्त्यवर्णेन यथा पूर्वमुक्तम्, आदिमः वर्णः इत्युक्ते माहेश्वरसूत्रे आदिमः वर्णः न इति समुदायस्य आदिः इत्येव अर्थः। एवम् अन्त्यः इत्यस्यापि माहेश्वरसूत्रे अन्तिमवर्णः इति अर्थः न, समुदायस्य अन्त्यः इत्येव अर्थः। अतः र इति समुदाये इति स्वीक्रियते चेत् अकारः अन्त्यः एव, अन्त्येन इता। र इति समुदायस्य अन्त्यः इत्वर्णः अकारः, अन्त्येन इता सहितः आदिः रेफः इत्येवं सूत्रस्य अन्वयः कर्तव्यः।
अतः इदं सर्वदा स्मर्तव्यं। माहेश्वरसूत्रे अन्तिमः वर्णः इत्यर्थः न, अन्त्येन इता इत्यस्य। एवम् आदेः इत्यस्य माहेश्वरसूत्रे आदिमः वर्णः इत्यपि अर्थः न। केचन प्रश्नाः वर्तन्ते। उच्चारणा रे र इत्यत्र अकारः उच्चारणार्थः। अतः तस्य कथं निष्कासयितुं शक्यते इति प्रश्नः नास्ति। उच्चारणार्थः इत्यतः प्रत्याहारे तस्य ग्रहणं नास्ति, उच्चारणमेव प्रयोजनं। तस्य निष्कासनम् उच्चारणार्थः इत्यतः एव तस्य निष्कासनं भवति, अन्यत् किमपि करणीयं नास्ति, तावदेव तस्य प्रयोजनम्। अतः तदर्थं सूत्रं नास्ति, उच्चारणार्थस्य निवारणार्थं सूत्रं किमपि नास्ति। प्रश्नाः भवन्तु, अहम् अन्ते उत्तरं वदामि, अग्रे गच्छामः आदौ, यतः अन्यथा अत्रैव स्थगितं भवेत्। प्रत्याहारेषु इतां न ग्रहणम्। अन्ते 15 निमेषान् उत्तरार्थं स्वीकरोमि। प्रत्याहारेषु इतां न ग्रहणम्, अयं विषयः मया गतपाठे निरूपितः। इत्संज्ञकवर्णाः प्रत्याहारे न स्वीक्रियन्ते। यद्यपि अ इ उण् ऋ लृक् सर्वत्र उदाहरणार्थम् अक् इति प्रत्याहारः क्रियते चेत् अ इ उण् ऋ लृक् अक्, नकारः मध्ये अस्ति, किन्तु नकारस्य ग्रहणं प्रत्याहारेषु न भवति। अक् प्रत्याहारे नकारस्य अन्तर्भावः न क्रियते। तस्य किमर्थं न क्रियते इत्यपि मया गतपाठे एव उदाहरणं दर्शितम्। अनुनासिकः इति एकम् उदाहरणं स्वीकृत्य, यदि अच् प्रत्याहारे ककारस्यापि अन्तर्भावः भवति तर्हि अनुनासिकः इति रूपं न स्यात्, अन्यत् किमपि अनिष्टं रूपं स्यात् इति दोषः मया गतपाठे दर्शितः। यदि न स्मरन्ति पुनः तत्र गतपाठे पश्यन्तु, अतः पुनः विवरणं न करोमि। एवञ्च किं निर्णीतं, प्रत्याहारेषु इतां ग्रहणं न भवति अनुनासिकः इत्यादि निर्देशात्। अनुनासिकः इति प्रयोगः पाणिनिना एव कृतः। यदि प्रत्याहारेषु इत्वर्णानां ग्रहणं भवति तर्हि अनुनासिकः इति रूपम् अपि न सिद्ध्यति, अत्र सन्धिकार्यं भवति। एवं बहवः दोषाः भवितुमर्हन्ति। अतः इत्संज्ञक वर्णानां प्रत्याहारेषु ग्रहणं न क्रियते। तदेव उत्तरत्र उक्तं, न हि अत्र नाम अनुनासिकः इत्यस्मिन् उदाहरणे ककारे परे अच् कार्यं दृश्यते। ककारे परे ककारः अच् प्रत्याहारे अन्तर्भवेत् यदि इत्संज्ञकवर्णाः प्रत्याहारेषु अन्तर्भवन्ति, तदा अत्रापि अच् कार्यं प्रसज्यते। कथम् इति गतपाठे उक्तमस्ति। नदी अस्ति इति उदाहरणं स्वीकृत्य, अतः अत्र एतादृशदोषाः भवन्ति इत्युक्तम्। अग्रिमा पंक्तिः, आदिरन्त्येन इत्येतत् सूत्रेण कृताः संज्ञाः प्रत्याहार शब्देन व्यवह्रियन्ते। मया प्रत्याहारः इति पदं बहुवारं प्रयुक्तं। प्रत्याहाराः के इति चेत् अण् अक् हल् इत्यादयः प्रत्याहाराः इत्यपि उक्तम्। तदेव अत्र उच्यमानमस्ति।
आदिरन्त्येन इत्येतत् सूत्रेण आदिरन्त्येन सहेता इति अनेन सूत्रेण कृताः संज्ञाः काः अण अक अच हल इत्यादयः ताः संज्ञाः प्रत्याहार शब्देन व्यवह्रियन्ते प्रत्याहाराः इति कथ्यन्ते। किमर्थमिदम् उक्तम् इति चेत् प्रत्याहारः इति पदं पाणिनिना कुत्रापि न प्रयुक्तम्। अतः पाणिनेः संज्ञा न प्रत्याहारः इति। अण अक इत्यादयः पाणिनेः सूत्रेण सिद्ध्यन्ति, किन्तु प्रत्याहारः इति यत् पदमस्ति तत् पदं कुत्रापि पाणिनिना न प्रयुक्तम्। किन्तु व्याकरणशास्त्रे भाष्यकारः एवम् अन्ये च प्रत्याहारः इति पदस्य प्रयोगं कुर्वन्ति। अतः अत्र उल्लिखितं, यद्यपि सूत्रे नास्ति तथापि अयं प्रत्याहारः इति अस्मिन् शास्त्रे व्यवह्रियते इति अत्र उक्तम्। अस्तु, एवञ्च कश्चन विषयः एतावता माहेश्वरसूत्रसम्बद्धः विषयः समाप्तः। इदानीं तत्सम्बद्ध पूर्वं ये प्रश्नाः पृष्टाः तत्र सम्बद्धाः सन्ति, इदानीमेव उत्तरं वदामि। इतः परम् अन्यः कश्चन विषयः आरभ्यते। लण् इत्यत्र अकारः अनुस्वारः खलु इति प्रश्नः अस्ति। आम्, अकारः अनुस्वारः, अतः एव सः इत्संज्ञकः वर्णः इति स्वीक्रियते। वाट् हैपन्स् टु ल? प्रत्याहारे अण् इत्यत्र अ इ उ एवं त्रयः वर्णाः सन्ति, अतः एव प्रत्याहारः इति कथ्यते। प्रत्याहारः नाम अत्र बहवः वर्णाः भवन्ति मध्ये, तेषां सर्वेषाम् एकं पदं भवति अण्। अण् इत्युक्ते कः अर्थः? अ इ उ। हल् इत्युक्ते कः अर्थः? ह य व र एवं बहवः वर्णाः। एवं र इत्यस्य कः अर्थः? र ल। ऋ लृ वर्णद्वयमस्ति, अतः र। सः एकः प्रत्याहारः। अण् इति यथा प्रत्याहारः एवं र इत्यपि कश्चन प्रत्याहारः। अतः अण् प्रत्याहारेण सह र प्रत्याहारं पश्यन्ति चेत् तदा तत्र ज्ञायते तत् समानम्। अण् प्रत्याहारः यथा अस्ति तद्वदेव र इति कश्चन प्रत्याहारः। If everywhere is only to help with pronunciation, how come लण् alone has the किमर्थं लण् इत्यत्र अकारः अनुनासिकः इत्संज्ञकः इति चेत् पाणिनिना र इति कश्चन प्रत्याहारः उपयुक्तः अस्ति। पाणिनिना प्रयुक्तः इति कारणात् तत्र प्रत्याहारः करणीयः एव। यतः प्रत्याहाराणाम् उपयोगः कुत्र कृतः? पाणिनेः सूत्रेषु कृतः। अस्माभिः कः प्रत्याहारः क्रियते इति कोऽपि न पृच्छति। पाणिनेः सूत्रेषु प्रत्याहारः उपयुक्तः चेत् तादृशप्रत्याहारः कथं सिद्ध्यति इति वक्तव्यं भवति। पाणिनेः सूत्रे र इति कश्चन प्रत्याहारः प्रयुक्तः अस्ति, तर्हि र प्रत्याहारः कथं सिद्ध्यति इति निरूपणीयं भवति। तन्निरूपणार्थं लण् सूत्रे अकारः इत् इति स्वीकृतम्। अन्यत्र किमर्थम् इत् न इति चेत् अन्ये प्रत्याहाराः पाणिनिना न प्रयुक्ताः, अतः अन्यत्र इत् न उच्चारणार्थः अकारः इति स्वीकृतम्। अस्तु, यतः प्रयोजनं वक्तव्यम्। इत्संज्ञा अस्ति अन्यत्र इति यदि उच्यते तर्हि प्रयोजनं दर्शनीयं। तादृशप्रयोजनं दर्शयितुं न शक्यते। किमर्थम् अत्र रण् इति प्रत्याहारः कर्तुं न शक्नोति? कर्तुं शक्नोति, किन्तु पाणिनिना न प्रयुक्तं खलु। अस्माभिः अतएव मया उच्यते किं पाणिनिना प्रयुक्तम् इति द्रष्टव्यं। यतः एतस्य प्रयोजनं पाणिनेः सूत्रेषु, प्रत्याहारस्य प्रयोजनं पाणिनेः सूत्रेषु, अस्माकं वाक्येन। अतः पाणिनिना किं प्रयुक्तम् इत्यवलम्ब्य तत्र विवरणं कर्तव्यं। रण् इति प्रत्याहारः पाणिनिना किमर्थं न प्रयुक्तः इत्यस्य उत्तरम् अहं वक्तुं न शक्नोमि, तत्तु पाणिनिः एव वदेत्। एकं तु उत्तरं वक्तुं शक्यते, अल्पाक्षरत्वम् अपेक्षितम्
इदानीं र इति इत्येव यदा वक्तुं शक्यते तदा रण् इति उच्यते चेत् एकम् अक्षरम् अधिकम् उक्तं भवति। सो पाणिनिः एवम् अक्षराणि व्यर्थं न करोति, अल्पैः अक्षरैः एव वक्तुं प्रयतते। अतः एकम् अक्षरं व्यर्थीकृत्य कश्चन प्रत्याहारः निर्मीयते इति नास्ति। अल्पाक्षरत्वम् इति अत्यन्तं प्रधानं पाणिनेः सूत्रेषु। अतः रण् इति प्रत्याहारः न कृतः स्यात् इति मया वक्तव्यं भवति। अण् अत्रापि अ इ उ वर्तन्ते, तद्वत् रण् प्रत्याहारे अपि ऋ लृ अपि वर्तते, किन्तु किमर्थं विशिष्टतया रेफः इत्युक्तम्? रण् इति प्रत्याहारः एव नास्ति, र इत्येव प्रत्याहारः। र इत्यस्य रेफः इति उच्यते, रेफः इति पदं प्रयुज्यते। रेफः अथवा रकारः समानः अर्थः। र ऋ प्लस् अ, र अकारेण सह रेफः, अतः रेफः इति प्रयुक्तं। नाम अन्यत् किं वक्तव्यम् इति प्रश्नः भवति। लण् सूत्रे अन्तिमं ण इत्यासीत्, तेन सह रण् इति तदेव स एव प्रश्नः बहुभिः पृष्टः, रण् इति किमर्थं न इति। रण् इति अस्माभिः वक्तुं शक्यते, पाणिनिना न उक्तम् इत्येव उत्तरम्। प्रत्याहार एकं तु अस्माभिः ज्ञातव्यं, प्रत्याहाराः बहवः भवितुमर्हन्ति, किन्तु सर्वे प्रत्याहाराः पाणिनिना न प्रयुक्ताः। ये प्रत्याहाराः पाणिनिना प्रयुक्ताः तेषां विषये एव अस्माभिः चिन्तनीयम्। अन्येषां विषये चिन्तयित्वा प्रयोजनं किमपि नास्ति, अस्माकं चिन्ता एव प्रयोजनम्, अन्यत् किमपि नास्ति। यतः अष्टाध्याय्याः अवगमनार्थं तेषां प्रयोजनं न भवति। अतः ये प्रत्याहाराः पाणिनिना प्रयुक्ताः तेषां सिद्धिः कथम् इत्येव प्रश्नः, तद्विषये एव चिन्ता क्रियते ग्रन्थे अपि। अतः एव मया पूर्वम् उक्तं 44 प्रत्याहाराः सन्ति इति। तावन्तः एव सन्ति वा इति चेत् अधिकाः भवितुमर्हन्ति, किन्तु कृत्वा किं प्रयोजनं? किमपि प्रयोजनं नास्ति। अतः एतावन्तः प्रत्याहाराः इति उच्यन्ते। एवमेव र प्रत्याहारविषयेपि रण् इति प्रत्याहारस्य प्रयोजनं नास्ति पाणिनेः सूत्रे। पुनः अल्पाक्षरत्वम् अत्यन्तं प्रधानं, सर्वदापि अल्पाक्षरत्वम् अस्माभिः द्रष्टव्यम्। रेफस्य रु इति संज्ञा किल, न तु र। रेफः नाम ऋ, दिस् इस् रेफा। रु अपि न र अपि न, ऋ एतावदेव रेफः नाम। र इति प्रत्याहारः, ऋ प्लस् अ, र इति कश्चन प्रत्याहारः। अयं रेफः न, र इति प्रत्याहारः। रेफः इति कस्य विषये उच्यते? ऋ इत्यस्य विषये उच्यते। अकारेण सह उच्चार्यमाणः रेफः इत्युक्तम्। अकारेण सह उच्चार्यमाणः ऋ इत्यर्थः। अस्तु, किमर्थं रण् प्रत्याहारः पाणिनिना न प्रयुज्यते इति प्रश्नः पुनः कृतः। उत्तरं समानं। किमर्थं न प्रयुज्यते? अल्पाक्षरत्वं नास्ति। र इत्यत्र अक्षरद्वयमस्ति, रण् इत्यत्र अक्षरत्रयमस्ति। लाघवं, लघुत्वं प्रधानम्।